कामद्रुहो हृदययन्त्रनजागरूका कामाक्षि चञ्चलदृगञ्चलमेखला ते आश्चर्यमम्ब भजतां झटिति स्वकीया सम्पर्क एव विधुनोति समस्तबन्धान् नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कुण्ठीकरोतु विपदं मम कुञ्चितभ्रू चापाञ्चितः श्रितविदेह भवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्भसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवलदृष्टिपातम् माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसारविन्द्यगिरिकुण्ठनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेश्चुलुकीकरोति कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा।